नमस्कारः। संस्कृतामृतपायिभ्यः वार्तावली दर्शकेभ्यः अभिवादनमस्तु। अहमस्मि सत्यप्रिया। संस्कृतसुधावर्षणेन परिप्लुतां वार्तावलीम् आदाय उपस्थितोऽस्मि अहं सुनील जोशी। किमिति संस्कृतानुरागलुब्धः इव संस्कृतमहिमानं प्रकीर्तयति भवान्? सत्यप्रिये, वार्तावली गुणानुरागिणः खलु अस्मदीयाः दर्शकगणाः। जानेऽहं यत् गुणानुरागेण सहैव विविधवृत्तिपटुत्वम् एव पुरुषत्वम् उच्यते। पात्रे त्यागी गुणे रागी संविभागी च बन्धुषु शास्त्रे बोधा रणे योद्धा स वै पुरुष उच्यते। जो सत्पात्र को दान दे, गुणों के प्रति अनुराग करे, बंधुजन के साथ मिल बैठकर सुख सुविधाओं का भोग करे, शास्त्र को सटीक समझे तथा युद्ध में वीरता से लड़े, वही सच्चा पुरुष है। One who donates to right person for noble cause, appreciates good qualities in others, shares joys and sorrows with brothers, gathers knowledge of science, and is an excellent warrior on battlefield is called man. पुरुषकारस्य कृते तु आधुनिके वेगान्विते जगति बहुविध घटना जातैः सह अस्मदीया सम्पृक्तिः मूलस्रोतो रूपा। तदर्थं चैव वार्तावल्याम् उपकल्पितोऽस्ति प्रवाही वार्ताक्रमः। योगी आदित्यनाथः उत्तरप्रदेशस्य मुख्यमन्त्रिपदभारं समभालयत्। लखनऊ नगरस्य स्मृत्युपवने उत्तरप्रदेशस्य राज्यपालेन रामनाईकवर्येण योगी आदित्यनाथं समेत्य 47 संख्याकाः नेतारोऽपि पदगोपनीयता प्रख्यापकैः शपथवचनैः प्रतिज्ञापिताः। अस्मिन् अवसरे प्रधानमन्त्री श्री नरेन्द्र मोदी, भाजपाध्यक्षः अमित शाहः, वरिष्ठनेता लालकृष्ण अडवाणी, गृहमन्त्री राजनाथ सिंहः, अन्ये च वरिष्ठराजनेतारः उपस्थिताः आसन्। उत्तरप्रदेशे नूतनस्य संघटित प्रशासनस्य आगमनात् परं भ्रष्टाचारं विरुध्य सजवं व्यवह्रियते। अत्र च अवैधतया प्रचालिताः पशुवधशालाः पिधीयन्ते। महिला सुरक्षाम् उद्दिश्य उन्मत्त युवजन विरुद्धं भूरि नगरेषु शास्तिप्रक्रियाः समनुष्ठीयन्ते। राज्यीय लोकसेवा आयोगद्वारा नियुक्तीनां प्रक्रियाम् आगाम्यादेशपर्यन्तम् अवरोद्धुमपि आदेशः प्रदत्तः। सर्वोच्च न्यायालयेन अयोध्या विवाद प्रकरणं मैत्रीपूर्णरीत्या सम्भाषणमाध्यमेन समाधातुं परामृष्टम्। मुख्य न्यायाधीशेन मध्यस्थतायाश्चापि सम्मर्शः प्रदत्तः। केन्द्र प्रशासनेन भाजपा नेतृभिश्च न्यायालयीय सम्मर्शोऽयं सत्कृतः। भारतीय जनता पार्टी संसदीय दलस्योपवेशने भाषमाणः प्रधानमन्त्री नरेन्द्र मोदी सदनकार्यजाते अधिकाधिकोपस्थित्यै सांसदान् प्रैरयत्। एप्रिल मासस्य 6 दिवसे समस्तेऽपि देशे दलीय स्थापना दिवसायोजनार्थं तेन कार्यकर्तारश्च समाकारिताः। कांग्रेस दलस्य प्रख्यातनेता प्राक्तनश्च विदेशमन्त्री SM कृष्णः भाजपादले सम्प्रविष्टः। दिल्ल्यां भाजपाध्यक्षस्य अमित शाहस्य उपस्थितौ असौ दलीय सदस्यतां स्व्यकरोत्। केन्द्रीय मन्त्रिमण्डलेन वस्तुसेवाकर विधेयक सम्बद्धं विधेयक चतुष्कम् अनुमतम्। केन्द्रीयेण समेकितेन संघशासि प्रादेशिकेन क्षतिपूर्तिनिर्धारणपरेण च वस्तुसेवाकरेण सम्बद्धानि विधेयकानि अस्मिन्नेव सत्रे संसदि प्रस्तोष्यन्ते इति सम्भाव्यते। राज्य वस्तुसेवाकर विधेयकं तावत् राज्य विधानसभाभ्यः स्वीकारणीयतां भजिष्यति। ब्रिटेन संसदः बहिः जाते आतङ्क्याक्रमणे आरक्ष्य अधिकारिणं समेत्य जनचतुष्टयं मृत्युमुपगतम्। प्रायः 40 संख्याकाः जनाश्च व्रणिताः। सुरक्षाबलेन आक्रान्ता व्यापादितः। प्रधानमन्त्रिणं नरेन्द्र मोदिनं समेत्य वैश्विकनेतृभिः सम्भूय आतङ्क्याक्रमणमिदं भर्त्सितम्। BCCI इति भारतीय क्रिकेट नियन्त्रणाभिकरणेन क्रीडकानाम् अनुबन्धराशिसूची प्रख्यापिता। सम्प्रति प्रतिवर्षं प्रथमश्रेण्याः क्रीडकेभ्यः 2 कोटि रूप्यकाणि, द्वितीयश्रेण्याः क्रीडकेभ्यः 1 कोटि रूप्यकाणि, तृतीयश्रेण्याश्च क्रीडकेभ्यः 50 लक्ष रूप्यकाणि प्रदास्यन्ते। रवीन्द्र जडेजा तावत् श्रेणी प्रोन्नतिं गतः। सम्प्रति असौ धोनी कोहलीभ्यां सह प्रथमश्रेण्यां राजते। नवदिल्लीस्थे श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे राष्ट्रीय पाण्डुलिपि संस्थायाः सहयोगेन सप्ताहत्रयव्यापिनी लिपि विज्ञान कार्यशाला समायोजिता। इयं कार्यशाला मासस्यास्य 3 दिनाङ्कतः समारभ्य 24 दिनाङ्के पूर्णतां गता। अस्यां कार्यशालायां शोधच्छात्राः, प्राध्यापकाः, आचार्याश्च भागं निरवहन्। शास्त्रेभ्यः ज्ञानग्रहणं तस्य च यथार्थतः आचरणम् एव वस्तुतः मानवरूपेण प्रतिष्ठाम् आददाति। पुरातनानि च शास्त्राणि संस्कृतभाषायामेव उपनिबद्धानि सन्ति।
एषां ज्ञाननिधीनां महासागरत्वेन विराजते वाराणसेयः सम्पूर्णानन्द विश्वविद्यालयः। सुरस सुबोध विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। संस्कृत भाषा नहि कथञ्चिदपि देशविशेषस्य जातिविशेषस्य धर्मविशेषस्य वा भाषा। इयं किल सार्वभौमभाषा। भारतवर्षे तु सहस्रशः संवत्सरेभ्यः भाषेयम् एतद्गतः वाङ्मयनिधिश्च प्रचुरप्रतिष्ठाम् आधत्ते। आसेतु हिमालयम् इयं संस्कृतभाषा नानारूपैः अध्ययनाध्यापनयोः केन्द्रस्थाने विराजते। अस्मिन्नेव विद्यादानक्रमे अन्यतमस्थानम् अलङ्कुरुते वाराणसेयः सम्पूर्णानन्द संस्कृत विश्वविद्यालयः। देशदेशान्तरेभ्यः सहस्रशः छात्रैः विश्वविद्यालयेऽस्मिन् ज्ञानप्रकाशः अधिगतः। विद्यापीठेऽस्मिन् पारे सहस्रम् अभिलेखाः सङ्कलिताः सन्ति। एते च पुरातन सामाजिक सांस्कृतिक व्यवस्थायाः अवबोधाय महत्वशाली स्रोतोरूपाः। आङ्ग्लैः भारतस्य ज्ञानं विज्ञाय अत्र शासनार्थम् एतस्य विद्यालयस्य प्राथमिकरूपेण स्थापना कृता। अत्रत्यान् पण्डितान् आहूय अध्यापनस्य व्यवस्था कृता। एतस्य प्रमुखम् उद्देश्यं वर्तते यत् अयं भारतदेशः अस्य भारतदेशस्य या संस्कृति वर्तते, भारतीय संस्कृति, विश्व संस्कृति, वैदिक संस्कृति, सर्वमानवहितकारिका संस्कृति, अत्रत्यानि यानि शास्त्राणि सन्ति, वेदाः, उपनिषदः, पुराणानि, धर्मशास्त्रम्, आयुर्वेदशास्त्रं, ज्योतिषं, छन्दशास्त्रं, कामशास्त्रं, चतुष्षष्टिकला इत्यादीनि शास्त्राणि भारतवर्षे सन्ति। तेषां सर्वेषां शास्त्राणां रक्षणार्थं तत् शास्त्रप्रतिपादितमर्यादायाः भारतीयजने जने तत्र प्रसारणार्थं च एतस्य विश्वविद्यालयस्य स्थापना तत्र विद्वद्भिः कृता। संस्कृतभाषायाः अभ्युन्नतये केन्द्रप्रशासनेनापि सुतरां प्रयत्यते। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य कुलपतेः आचार्य यदुनाथ दुबेवर्यस्य अनुसारं विश्वविद्यालयस्य विकासाय इतोपि अधिकतरं व्यवहरणीयमस्ति। यदा केन्द्रीय विश्वविद्यालय संस्कृत विश्वविद्यालयः यदि भवेन्नाम तर्हि अस्य विश्वविद्यालयस्य महती ख्यातिः अपि भविष्यति। वाराणसेयः सम्पूर्णानन्द संस्कृत विश्वविद्यालयः 1917-तमाब्दे शासकीय संस्कृत महाविद्यालयरूपेण संस्थापितः आसीत्। तस्मिन्नेव शताब्दे 58 वर्षे उत्तरप्रदेशस्य तत्कालीन मुख्यमन्त्रिणः डॉक्टर सम्पूर्णानन्दस्य विशेषप्रयासान् अनुसृत्य अयं विश्वविद्यालय प्रतिष्ठाम् आपादितः। तदा चायं वाराणसेय संस्कृत विश्वविद्यालयत्वेन अभिधानम् आप्तवान्। ततोऽनन्तरं तस्मिन्नेव शताब्दे 74तमे वत्सरे अस्य विश्वविद्यालयस्य अभिधानं परिवर्तितम्। इदं च विद्यापीठं सम्पूर्णानन्द संस्कृत विश्वविद्यालयत्वेन प्रतिष्ठितम्। वार्तावलीवृत्तं डीडी न्यूज़। निःशेषोऽपि आनन्दः अधिगतो अस्माभिः अस्याः संस्थायाः परिचयमाध्यमेन। किमुक्तम्? अधिगतोऽस्माभिः। अद्यत्वे तु सुनीलः सन्धिप्रयोगप्रियः लक्ष्यते। आम्, अद्यत्वे तावत् सन्धिप्रकरणमेव व्याख्याप्यते अस्मदीये सरलसंस्कृतशिक्षणक्रमे। अद्य च तावत् पूर्वरूपसन्धिः। नमस्कारः। वार्तावल्याः संस्कृतशिक्षणक्रमे भवतीनां च अद्य पुनः स्वागतम्। पूर्वतनकक्षायां वयं सन्धिं पठितवन्तः। अद्य पुनः सन्धिं पठिष्यामः। एषा गोलाकृतिः, एतत् काष्ठफलकम्, अधुना सन्धिः,
अधुना एषा वैजयन्ती, एषा अद्य वयं पूर्वरूपसन्धिं पठिष्यामः। कः अपि, कः अत्र कः विसर्गः वर्तते, किमस्ति? अग्रे अपि वर्तते, अग्रे यदा विसर्गस्य अनन्तरम् अ भवति तदा विसर्गम् ओ भवति, तदा विसर्गस्य कृते ओ भवति। तो किं भवति? को अपि, किं भवति? यदा को अनन्तरम् ओ अनन्तरं को इत्यस्य अनन्तरम् अ भवति तदा पूर्वरूपसन्धिः भवति, तदा एवमेव यदा ए भवति पदान्ते अनन्तरम् अ भवति तदापि पूर्वरूपसन्धिः भवति। यदा कः अपि, कः इत्येवं भवति। कोऽपि, कोऽपि किं भवति? एषः अवग्रहः, एषः कोऽपि, अस्य उच्चारणं नहीं भवति, अस्य उच्चारणं नहीं भवति। अहं शिक्षकः अस्मि, शिक्षकोऽस्मि, किमस्मि? शिक्षकोऽस्मि। भवान् अत्र आगच्छतु। सुधीरः, सुधीरः अस्ति, सुधीरः सुधीरोऽस्ति, एवमेव। यथा कः अपि, कः अस्ति, कोऽस्ति, सुधीरः अस्ति, सुधीरोऽस्ति। सुधीरः छात्रः अस्ति, सुधीरः सुधीरः छात्रोऽस्ति, सुधीरः उपविशतु। अस्मिन् कक्षे अत्र, अस्मिन् कक्षे अत्र, अस्मिन् कक्षेत्र, अस्मिन् कक्षेत्र। अहम् अत्र पठामि, अहम् अत्र पठामि। गृहेऽपि पठामि, गृहेऽपि पठामि। पुस्तके अत्र संस्कृतम् अस्ति, पुस्तके अत्र संस्कृतम् अस्ति। पुस्तकेत्र, पुस्तकेत्र किमस्ति? पुस्तकेस्त। भवान् अत्र आगच्छतु। एषः चन्दनः अत्र, चन्दनः चन्दनः अत्र, चन्दनोत्र किं भविष्यति? चन्दनोत्र तिष्ठति, चन्दनोत्र हेमन्तोऽपि तिष्ठति, हेमन्तः अपि, हेमन्तः हेमन्तोऽपि किमस्ति? हेमन्तोऽपि। अहं जीतराम भट्टः, अहं जीतराम भट्टः अस्मि, अहं जीतराम भट्टोऽस्मि, अहं जीतराम भट्टोऽस्मि। सर्वे अस्मिन्, सर्वे अस्मिन् कक्षायां पठन्ति, सर्वे गृहेऽपि वसन्ति। एषः सङ्गीतकारोऽस्ति, अहं गायकोऽस्मि। एषः शिक्षकोऽस्ति, भवती छात्रा अस्ति। यत्र छात्रा भवति तत्र तु दीर्घसन्धिः भवति, तत्र विसर्गः नास्ति। गच्छतु। यदा पूर्ववर्णः हलन्तः भवति, अग्रे स्वरः भवति, तदा परस्परम् एवं प्रकारेण सन्धिः भवति। अहमस्मि, अहमस्मि। भवती अत्र आगच्छतु। यथा अहमस्मि शिक्षकः, अहमस्मि शिक्षकः। भवती वदतु। अहमपि शिक्षकः, अहमपि, अहमपि शिक्षिका। गच्छतु। अहम् अत्र पाठयामि, अहम् अत्र पाठयामि। साम्प्रतम् एकं गीतं। त्यज प्रमादं जागृहि शीघ्रम्, त्यज प्रमादं जागृहि शीघ्रम्, द्रुतमुत्तिष्ठ प्रकुरु पुरुषार्थम्, प्रकुरु पुरुषार्थम्, उन्नतिं कुरु विकासं कुरु, उन्नतिं कुरु विकासं कुरु, प्रकर्षं कुरु प्रयासं कुरु, प्रकर्षं कुरु प्रयासं कुरु, देश सेवां प्रकुरु सत्कार्यं, देश सेवां प्रकुरु सत्कार्यं, द्रुतमुत्तिष्ठ प्रकुरु पुरुषार्थं, द्रुतमुत्तिष्ठ प्रकुरु पुरुषार्थं, सज्जनानां संगतिं कुरु, सज्जनानां संगतिं कुरु, दुर्जनानां विरोधं कुरु, दुर्जनानां विरोधं कुरु, सर्वदा कुरु चिन्तनं बाढं, सर्वदा कुरु चिन्तनं बाढं, द्रुतमुत्तिष्ठ प्रकुरु पुरुषार्थं, द्रुतमुत्तिष्ठ प्रकुरु पुरुषार्थं। शोभनं सम्पन्नायं कक्षा। आगामी सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। नमस्कारः।
अधुना कोत्र विषयः उपस्थापनीयः? न जानाति वा? विषयस्तु पाक्षिकोऽस्ति, न हि त्वं माम्। बाल्यादारभ्य एव चलचित्रजगति सकलजनेभ्यः आनन्दिनी यौवने च लावण्यस्वरूपिणी अभिनेत्री नन्दा अद्यास्ति संस्मरणीया। ये समा प्रिय दर्शकाः, अभिज्ञानशाकुन्तलीय शकुन्तलाम् इव मनोज्ञ मोहक लावण्यलसिता मृगनयनी मृदुवादिनी लोकनन्दिनी नन्दा। भावाभिनय पटुत्वं तु नन्दायाः सहज गुणः आसीत्। भारतीय चलचित्र जगति सुसंस्कृतकुलीन स्त्री शक्तेः प्रतिमूर्तिरिव प्रतिष्ठाम् आवहति। लिखा है तेरी आँखों में किसका अफसाना। अतीत कालिकी प्रतिभा संपन्ना रूपवती अभिनेत्री नंदा। भावस्पर्शिना स्वकीयाभिनयेन हिंदी मराठी चलचित्रेषु चैतन्यमिव आदधाना नंदा गतशताब्दीये 48 वर्षे मंदिर इति चलचित्रे बालकलाकाररूपेण चलचित्रजगति पदार्पणं व्यदधात्। तुम नंदू हो ना? क्यों? तुम्हें कोई शक है? तुमने मुझे नहीं पहचाना। मैं क्यों पहचानूं? मैं कमली हूँ। नंदू, वो बचपन का जमाना, तुमने मुझे टांगे से बचाया था, मुझे दही खरीद कर दिया था। वी शांताराम निर्मितं तूफान और दिया इति चलचित्रम् अवलम्ब्य नंदा अभिनेत्री रूपेण रजतपटे प्रथमवारम् आविर्भूता। अस्य च चलचित्रस्य साफल्यं तस्यै प्रतिष्ठादायकं सिद्धम्। भैया मेरे राखी के बंधन को निभाना, भैया मेरे छोटी बहन को न भुलाना, भैया मेरे। गतशताब्दे षष्ठ सप्तम दशकावधौ नंदया इत्तेफाक, नींद हमारी, ख्वाब तुम्हारे, कानून, तीन देवियां, गुमनाम, बेदाग समेषु नाना विधोत्तम चलचित्रेषु अभिनीतम्। शशि कपूरेण सह तस्याः युगलं दर्शकेषु नितरां लोकप्रियतां गतम्। समा है ये प्यार का, किसी के इंतजार का, दिल ना चुरा ले कहीं मेरा, मौसम बहार का। प्रेमरोग चलचित्रे चरित्राभिनेत्री रूपेणापि नन्दायाः अभिनयः प्रकृष्टां लोकप्रशंसाम् अद्य गच्छत्। बस कर लड़की, बस कर। मुझे ऐसा ही कुछ लग रहा था। खबरदार, जो किसी से जिक्र भी किया तो नहीं इस बात का। सुना? किसी से जिक्र भी नहीं करना। मनोहारिणी स्मितवदना नंदा नूनं चलचित्रानुरागिणां स्मृतिकुञ्जेषु उत्फुल्ल कुसुमरूपेण चिराय राजिष्यते। नाना करते प्यार तुम्हीं से कर बैठे, नाना करते प्यार तुम्हीं से कर बैठे, करना था इनका मगर। सत्यम बंधु प्रेम प्रपूर्णा ममत्वमयी भगिनी, संतति स्नेहाकुलिता वात्सल्यरस वाहिनी माता, उत वा प्रणयिनी प्रियवादिनी नायिका अभिनेत्री नंदा तु स्त्री जीवनस्य सर्वासु एव भूमिकासु निलीना एव लक्ष्यते स्म। इदमेव तस्याः चिरस्मरणीयत्वम्। नन्दायाः अभिनयजीवनम् उच्चावचस्परिस्थितिभिः अभिभूतं सुखदुःखयोः चक्रेण दोलायमानमिव च अवर्तत। सत्यप्रिये मन्ये इदमेव जीवनं, क्वचित् दुःखोद्वेलितं, क्वचित् सुखोत्फुल्लम्। ये जीवन है, इस जीवन का यही है
यही है, यही है, यही है छाँव धूप, ये जीवन है। दर्शकाः, अस्य स्पर्धागीतस्य गेयतानुकूलमौलिकानुवादः भवद्भिः मार्च मासस्य 27 दिनं यावत् अस्मभ्यं प्रेषणीयः। प्रतीक्षामहे वयम्। पत्रोल्लेखक्रमे च तावत् ओमानदेशे कार्यरतः केरलीयः सजीवनः लिखति यत् वार्तावली प्रतीकरूपं गतिमच्चक्रं नूनम् अतीव प्रेरणास्पदम्। तत्र यदि काचित् सूक्तिरपि विलिख्यते चेत् अस्य शोभा द्विगुणत्वम् एष्यति। अहो, अद्भुतेयं संस्तुतिः। कृतज्ञाः स्मः महोदय। सत्यप्रिये, वार्तावल्याः फेस्बुक सम्पर्के अस्माभिः ये विविधप्रभागाः स्वतन्त्ररूपेण उपस्थाप्यन्ते तानाधिकृत्य बहुशः प्रतिक्रियाः दर्शकैः प्रस्तूयन्ते। तत्रैव महेन्द्रकपूरविषयकं स्मृतिचित्रम् अवलोक्य प्रसन्नतापूर्वकं लक्ष्मी श्रीनिवासकृष्णन् सूचयति यत् कैशोर्यात् प्रभृति अहं महेन्द्रकपूरवर्यस्य सहृदयोऽस्मि। शोभना अभिव्यक्तिरेषा फेस्बुक पटलीया। दर्शकाः पत्रमाध्यमेन उत वा ट्विटर फेसबुक सन्देशमाध्यमेनापि वयं पौनः पुन्येन भवतां प्रतिक्रियाः परिज्ञातुम् उत्सुकाः। वीडियो मेसेज इति दृश्यांकित सन्देशप्रेषणमपि अस्माभिः स्वीकार्यमस्ति। इदानीं च उपस्थितास्ति अस्मदीया प्रयाणवेला। शुभङ्करः सदाशिवः शिवमातनोतु सर्वेभ्यः शुभमस्तु तावत्। उर्वारुकमिव बन्धनात्